अथ श्री सूत चतुर्थे यज्ञ वैभव खंडे त्रिचत्वारिंशोध्याय सूत उवाच भूयोपि पाप प्रवदाम्यहं महत्या श्रद्धया युक्ताः शृणुतो ब्रह्मवित्तमाः निर्मितानि शिवेनैव भूमौ स्थानानि देहिनाम् सर्वपापविशुद्ध्यर्थम् तानि वक्ष्याम्य शेषतः अमरेशमिति प्रोक्तम् स्थानम् सर्वार्थसाधकम् ॐ कार महेश्वरी तत्र देवं च देवीं च श्रद्धाया पर्यास ह संपूज्य मुच्यते सर्वपात गई महास्थानमस्ति भूमि तले द्विजाः सोमनाथः शिवस्तत्र शिवासा पुष्करे क्षणी तत्र देवं च देवीं च श्रद्धाया परयासः ततन्नाम नातु सम्पूज्य मुच्यते सर्वपातगईः नैमिषाख्यम महास्थानमस्ति तत्र महेश्वरः देवदेवाभिधा प्राज्ञा देवी सा लिंगधारिणी तत्र देवं च देवीं च श्रद्धया परयासः सह तत्तन्नाम्ना तु मुच्यते सर्वपातक पुष्कराख्यम महास्थानमन्यदस्ति महीतले रजो गंधिर्महादेव पुरुहुता महेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तन नाम नादु मुच्यते सर्वपात गई आषाढी नाम बिप्रेंद्रा स्थानमस्ति महितले आषाढी शोहरस्तत्र रति सा परमेश्वरी तत्र देवं च देवीम च श्रद्धया परया सः तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातगैः चण्डमुण्डीसमाख्यम् तु स्थानमन्यन्महत्तरम् दण्डी तत्र महादेवो दण्डिनी परमेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः भारभूतिरिति ख्यातमस्ति स्थानं महत्तरम् भारभूतिर्महादेवो भूतिः सा परमेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः नाकुलं नाम संशुद्धमस्ति स्थानं महीतले नकुलीशो हरस्तत्र शिवा सैव प्रकीर्तिता तत्र देवं च देवीं च श्रद्धाया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः हरिश्चन्द्रसमाख्यं च स्थानमस्ति महीतले हराख्यः शङ्करस्तत्र चण्डिकाख्या महेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः श्रीपर्वतसमाख्यम् च स्थानमस्ति महत्तरम् मायावी शङ्करी तत्र शङ्करस्त्रिपुरान्तकः तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः जप्येश्वरमिति ख्यातं स्थानमस्ति महत्तरम् त्रिशूलाशङ्करी तत्र त्रिशूली परमेश्वरः तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु संपूज्य मुच्यते सर्वपातकैः आम्रातकेश्वरं नाम स्थानमन्यत् शुशोभनम् तत्र सूक्ष्माभिधो रुद्रः सूक्ष्माख्या परमेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातगैः महाकाल इति प्रोक्तमन्यदस्ति महत्तरम् महाकालो शंकरी सामहेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु संपूज्य मुच्यते सर्वपातकैः मध्यमाख्यं महास्थानमस्ति माया बिषअपहं तत्र सर्वः शिवः परमेश्वरी तत्र देवं च देवीं च श्रद्धया परयासः ततन्नामनातु संपूज्य मुच्यते सर्वपातकैः केदाराख्यम महास्थानमस्ति भूमितले शुभम ईशानाख्यो हरस्तत्र देवी सा मार्गदायिनी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु संपूज्य मुच्यते सर्वपातकैः भैरवाख्यम् महास्थानम् भवरोगस्य भेषजम् भैरवः शङ्करस्तत्र भैरवी परमेश्वरी तत्र देवम् च देवीम् च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपात गया नाम महाक्षेत्रमस्ति मस्ती भूमि तले शुभम मंगलाख्या महादेवी शंकरा प्रपिता महा तत्र देवं च देवीं च श्रद्धया पर्यास ह तन्नाम्ना तु संपूज्य मुच्यते सर्वपात कुरुक्षेत्रमिति ख्यातमस्ति क्षेत्रं महीतले शिवास्थाणु तत्र शिवः स्थाणु तत्र देवं च देवीं च श्रद्धया परया तन्नाम नातु संपूज्य मुच्यते सर्वपातः गहि लाकु लाख्यम महास्थानमस्ति सर्वार्थ साधकम् स्वयं भूस्तत्र देवेशः शिवा स्वायंभुवी मता तत्र देवम च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य सर्वपापैः प्रमुच्यते अन्यत्कनखलम् नाम स्थानमस्ति महत्तरम् उग्रस्तत्र महादेवः शिवोग्रा मुनिपुङ्गवाः तत्र देवम् च देवीम् च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः विमलेश्वरमित्युक्तमन्यदस्ति महीतले विश्वस्तत्र महादेवो विश्वेशा परमेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः अट्टहासमिति प्रोक्तमन्यदस्ति महत्तरम् महानन्दोहरस्तत्र महानन्दामहेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः महेन्द्रमिति विख्यातमन्यदस्ति महीतले हरो महान्तकस्तत्र शिवा सा तु महान्तका तत्र देवम च देवीम च श्रद्धाया परयासः ततन्नाम नातु सम्पूज्य मुच्यत सर्वपात गई नाम महास्थानमस्ति भीती तत्र भीमेश्वरो देवः शिवा भीमेश्वराभिधा तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः वस्त्रापथमिति ख्यातमस्ति स्थानं महत्तरम् भवस्तत्र शिवः साक्षाद् भवानी परमेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः अर्धकोटिरिधिख्यातमन्यदस्ति सुशोभनम् देवस्तत्र महायोगी रुद्राणी च महेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः अविमुक्तमिति ख्यातमन्यदस्ति सुशोभनम् महादेवाभिधा शम्भुर्विशालाक्षी शिवापरा तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः महालयमिति ख्यातमन्यदस्ति सुशोभनम् रुद्रस्तत्र हरहासक्षण महाभागा शिवा तत्र देवम् च देवीम् च श्रद्धाया परयासा तत्तन्नाम नातु संपूज्य मुच्यते सर्वपातके गोकर्णाख्यम महास्थानमस्ति भूमितले शुभम महाबलो शिवासा भद्रकर्णिका तत्र देवं च देवीं च श्रद्धया परयासः सह तत्तन्नाम्ना तु संपूज्य मुच्यते सर्वपातकैः भद्रकर्ण महास्थानमस्ति भद्रकरं परम् भद्रा तत्र महादेवी महादेवः शिवाभिधः तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः सुवर्णाक्षमिति प्रोक्तमन्यदस्ति महत्तरम् शिवस्तत्र सहस्राक्ष उत्पलाक्षी शिवापरा तत्र देवम् च देवीम् च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः स्थाणुसंज्ञम् महास्थानमस्ति भूमितले शुभम् शिवः स्थाण्वीशरस्तत्र शिवास्थाण्वीश्वरी परा तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः कमलालयुक्तमस्तिस्थन महत्तरम् कमलाख्यो हरस्तत्र कमलाख्या महेश्वरी तत्र देवं च देवी श्रद्धया पर सह तत्न्ना तो मुच्यते सर्वपातगैः छागण्डलमिति प्रोक्तमन्यदस्ति महत्तरम् कपर्दी तत्र देवेशः प्रचण्डाख्या महेश्वरी तत्र देवम् च देवीम् च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः कुरण्डमिति विख्यातमन्यदस्ति सुशोभनम् ऊर्ध्वरेताहरस्तत्र त्रिसन्ध्याख्या शिवा परा तत्र देवम् च देवीम् च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः मा कोटाख्यं महास्थानमण्यदस्ति महीतले महोत्कटोहरस्तत्र शिवासा मुकुटेश्वरी तत्र देवम च देवीम च श्रद्धाया परयासः ततन्नामना मुच्यते सर्वपातकैः मंडलेश्वर संयम च स्थानमस्ति महत्तरम् श्रीकंठस्तत्र देवेशः शंकरी शांडकी मता तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु संपूज्य सर्वपातकैः कालञ्जरमिति ख्यातमस्ति स्थानम् महीतले नीलकण्ठोऽहरस्तत्र शिवा काली प्रकीर्तिता तत्र च देवीं च श्रद्धया तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः शङ्कुकर्णम् महास्थानम् सर्वदोषनिवारणम् महातेजाहरस्तत्र ध्वनिः सा परमेश्वरी तत्र देवं च देवीं च श्रद्धया परया सह तत्तन्नाम्ना तु सम्पूज्य मुच्यते सर्वपातकैः स्थूलेश्वरसमाख्यम् तु स्थानमस्ति महत्तरम् स्थूलस्तत्र महादेवः स्थूला सा परमेश्वरी तत्र देवं च देवीं च श्रद्धाया परयासा तत्त्वनाम नातु सम्पूज्य मुच्यते सर्वपातकैः ही श्रीमद्भियाग्रपुराक्यं तु स्थानमस्ति महीतले हरह सभापतिस तत्र शिवादभ्रसवापति तत्र देवं च देवीं च श्रद्धाया पर्यास हर तत्त्वनामना दुसंपूज्य मुच्यते सर्वपातगै यत्र नृत्यति देवेशः स्वात्मानंद प्रमोदता यत्र नृत्यन्तमीशानमम्बिका परिपश्यते यत्र भक्तिमताम् नृणाम् प्रसीदति महेश्वरः यत्र नृत्यन्तमीशानमम्बिका परिपश्यते स्थानानामपि सर्वेषामेतत्स्थानम् महत्तरम अत्र जप्तम हुतम दत्तम संखेय गुणाधिकम अस्मिन्नेव महास्थाने शिवगंगाविदं परम तटाकमस्ति दक्षिणे नृत्यति ईश्वरः तस्मिन्नेव तटाकेयो नित्यं स्नात्वा द्विजानरः दृष्ट्वा दभ्रसभानाथम् परम श्रद्धया सह अष्टोत्तरसहस्रं तु मन्त्रमाद्यं षडक्षरं जपति प्रीतिसंयुक्तः प्रसिद्धर मुच्य आदिष संयुक्त पर्व्यार्द्रदिनेथा तटाकेस्ना प्रसिद्धर मुच्यते आदि वृषभ प्राप्ते तटाकृषोदना महापाप प्रसिद्धर मुच्यते आदि मिथुनमें महत्तरे कृष्णाष्टम्यां नर स्ना प्रसिद्धर मुच्यते आषाढे तु चतुर्दश्याम् कृष्णपक्षे समाहितः तटाकेऽस्मिन्नरः स्नात्वा प्रसिद्धैरपि मुच्यते श्रावण्याम् पौर्णमास्याम् तु तटाकेऽस्मिन् समाहितः स्नात्वा तु पातकैः सर्वैः प्रद्धर मुच्य क्या स्थित चाके जन्मर्षे चाकवासरे नर स्ना तटाकेस्म प्रसिद्धर मुच्य प्राप्ते भगनक्षत्रक नर प्रातः स्नात्वा तटाकेऽस्मिन् प्रसिद्धैरपि मुच्यते आदित्ये वृश्चिकम् प्राप्ते पावकस्य दिने नरः प्रातः स्नात्वा तटाकेऽस्मिन् प्रसिद्धैरपि मुच्यते आदित्ये चापसंयुक्ते रौद्र नक्षत्र के नरः स्नानं कृत्वा तटकेस्मिन् प्रसिद्धैर्पि मुच्यते आदित्ये मकरं प्राप्ते पुण्यरक्षे चार्कवासरे नरः स्नानत्वा तटकेस्मिन् प्रसिद्धैर्पि मुच्यते माघमासि मघर्षे तु तटाकेऽस्मिन्महत्तरे स्नानं कृत्वा महापापैः प्रसिद्धैरपि मुच्यते फाल्गुने चोत्तरे मर्त्यस्तटाकेस्मिन्महत्तरे स्नानं कृत्वा महापापैः प्रसिद्धैरपि मुच्यते अनेन सदृशम् स्थानम् नास्ति लोकत्रयेष्वपि अत्रैव वर्तमानस्तु मुच्यते भवबन्धनात् अत्र ब्रह्मविदाम् नित्यमन्नम् पेयम् ददाति यः सर्वपापविनिर्मुक्तः स याति परमाम् गतिम् गृहं वा मठिकाम् वापि प्रदत्त्वात्रैव योगिने सर्वपापविनिर्मुक्तः शङ्करं याति मानवः स्थानमेतत्पुरा शम्भो सर्वदोषनिवृत्तये निर्ममे सर्वजन्तूनाम् केवलं करुणाबलात् अनेककोटिभिः कल्पैरर्जितैः पुण्यराशिभिः स्थानमेतन्मनुष्याणाम् सिध्यत्यत्यन्तशोभनम् सर्वमुक्तमतिशोभनम् मया पापराशि निर्णाम् नृणाम् स्थानमेतदतिशोभनं सदा सेवनीयमखिलैस्तु जन्तुभिः इति श्रीस्कन्दपुराणे सूतसंहितायाम् चतुर्थे यज्ञवैभवखण्डे पापशुद्ध्युपायकथनम् नाम त्रिचत्वारिंशोऽध्यायः अथ चतुश्चत्वारिंशोऽध्यायः सूतौ उवाच अथातः सम्प्रवक्ष्यामि द्रव्यशुद्धिम् समासतः श्रद्धया सह विप्रेन्द्राः शृणुतात्मविशुद्धये आत्मानात्मेति विप्रेन्द्र द्विधा द्रव्यम् व्यवस्थितम् आत्मद्रव्यम् स्वयम् शुद्धम् सत्यज्ञानादिलक्षणम् सत्तामात्रेण दोषोऽस्ति स्वतः शुद्धम् यतः सदा यदि सत्ता स्वतो शुद्धा दुष्टं सर्वं भवेत् सदा दुष्टसत्ताभिसम्बन्धाद्दुष्टस्पृष्टम् सदा खलु तथा सति विशुद्धम् तु नासिध्यत्येव किञ्चन सत्ताशून्यं तु तुच्छं स्यात् सत्ताशुद्धा स्वतस्तथा ज्ञान शुद्धमे स्वतः सदा अशुद्धिजडूपे दृष्टा सर्वजनपी स्वतः स्फु तो ज्ञानदुष्टम भवेद्यदि दुष्टमेव दुष्टमे भवेस दुष्टस्फुरणसङ्गमात् तथा सति विशुद्धम् तु न सिध्यत्येव किञ्चन वस्तु स्फुरणशून्यम् तुच्छमेव दुष्टकारणविज्ञाने दोषोऽस्तीति वदेद्यदि अभिव्यञ्जकवृत्त्या तु ज्ञाने दोषो न च स्वतः अन्यथा सकलम् ज्ञानम् दुष्टमेव स्वतो भवेत् अतः स्फुरणरूपम् तु ज्ञानम् शुद्धम् सदैवतो आनन्दस्तु स्वयं शुद्धः पुरुषैरर्थ्यते यतः अशुद्धः सर्वथा भावो नार्थ्यते पुरुषैः खलु ब्रह्मादिस्तम्बपर्यन्तैरर्थ्यते हि सुखं सदा विषयेन्द्रियसम्पर्काज्जन्यते हि सुखम् सदा न दृश्यते ततो दुष्टमिति चेत्त सङ्गतम् अभिव्यञ्जकवृत्त्या हि सुखे दोषो न च स्वतः आत्मरूपम् सुखम् नित्यम् नैव जन्म विनाशवत् प्रेमालम्बनतः स्वात्मा सुखमेव न संशयः आत्मनश्च सुखस्यापि प्रेमालम्बनता सदा विद्यते तस्तयोरैक्यम् वस्तुतस्तु सुखात्मनोः अतश्चात्मतया नित्यं सुखं निर्दोषमेव हि अतः सत्यचिदानन्दः स्वतः शुद्धो न संशयः सत्यादिलक्षणम् चात्मद्रव्यं शुद्धं ततः स्वतः अज्ञानोपाधि संपरकाद शुद्धमिब विशुद्धि परमातस्य ज्ञानादेव न कर्मणा स्वतः शुद्धस्य च ज्ञानाद शुद्धि स्वात्मवस्तुनः अज्ञानस्य निवृत्तैव शुद्धिः स्वाभाविकी भवेत् कर्मणा शुद्धिरुत्पन्ना यदि सा तस्य नश्यति कर्मसाध्यमनित्यम् हि न नित्यं सम्मतं हि तत् सच्चिदानन्दरूपात्मा नित्यशुद्धः स्वयं स्वतः अज्ञानं जीवता तस्य नैवस्वाभाविकी सदा अतो जीवेश्वरायकत्वज्ञाना देवात्म वस्तुनः विशुद्धि परमा प्रोक्ता कर्मणा न कथञ्चन अज्ञानेनावृतो जीवो व्यवहारे तु कर्मणा वेदोदितेन शुद्धिः परास्यतु अनात्मरूपं यद्रव्यमशुद्धं तत्स्वभावतः तथापि व्यवहारे तु विशुद्धिस्तस्य कीर्तिता आध्यात्मिकादिभेदेन द्विधानात्मा व्यवस्थितः देहेन्द्रियाद्यहं बुद्धि माध्यात्मिकं भवेत् पृथिव्यादीनि भूतानि भौतिकानि तथैव च शब्दस्पर्शादयः प्रोक्ता आधिभौतिकसङ्गिताः वेदोदिताच्च संस्काराच्छिवभावनयापि च तथाहिंसादिराहित्याद्देहशुद्धिर्द्विजा भवेत् इन्द्रियाणामधिष्ठातृदेवतास्मरणादपि शिवभावनया चापि विशुद्धिर्द्विजपुङ्गवाः प्राणायामादधिष्ठातृदेवता स्मरणादपि शिवभावनया प्राणस्य सुव्रताः निषिद्धचिन्तनाभावाच्छिवभावनयापि च मन आदेस्तु विप्रेन्द्रा भवेच्छुद्धिर्न संशयः समाधौ विलयश्चापि विशुद्धिः परिकीर्तिता देहादेस्तु विशुद्ध्यात्मा शुद्धोऽहमिति बिभ्रमात् स्वात्मानं मन्वते शुद्धम् सा शुद्धिर्व्यावहारिकी अशुद्धिया शुद्धवद्भाति शरीरादेस्तु चेतनः व्यवहारे यथा चंद्रो निश्चलोपि चलत्यपि भूत भौतिक रूपाणां विशुद्धिर ब्रह्म भावनात् भवत्येव न सन्देहः सत्यमुक्तम् मयैव तु ब्रह्मभावनया सर्वं विशुद्धमिति पश्यतः न हेयं विद्यते किञ्चित् सत्यमेव न संशयः ब्रह्म सर्वमिति भावना वा विना विशुद्धिर्द्रव्याणाम् न सिद्ध्यति कदाचन शुद्धिः कृच्छ्रेण सिद्धापि द्विजा वेदार्थपारगाः अशुद्ध्या चावृतम् सर्वम् धूमेनाग्निर्यथावृतः तथापि शुद्धीकर्तव्या व्यवहारेऽखिलस्य तु वेदसिद्धेन मार्गेण श्रेयस्कामैर्मनीषिभिः चण्डालाद्यैस्तु संस्पृष्टम् मृण्मयम् पक्वमुत्सृजेत् प्रक्षालयेदपक्वम् तु प्रोक्षयेद्वाकुशोदकैः पक्वम् शूद्रेण संस्पृष्टम् प्रोक्षणादेव त्याज्यमेवोपयुक्तम् स्यात्पुनः पाकेन वा शुचि आकाराद्वितयात्मस्थम् मृण्मयम् तु पुरातनम् अग्निदाहेन संशुद्ध्येन्नूतनम् क्षालनेन तु विष्ठया मृण्मयम् स्पृष्टमुपयुक्तम् परित्यजेत् अपक्वं क्षालयेच्छुद्ध्यै बहुशस्तु कुशोदकैः उदक्याशुचि शुचि संस्पृष्टम् यज्ञपात्रम् तुदारभम् उपयुक्तम् त्यजेदन्यत्क्षालयेच्च कुशाम्भसा विलोक्यदेशकालादिद्रव्यम् द्रव्यप्रयोजनम् स्वोपपत्तिमवस्थाम् च पुनः शौचं समारवेत् अन्नम् द्रोणादिकं पक्व मन्त्याद्यस्पृश्य दूषितम् क्षालनेन बिघातेन परिशुद्धं हि चापदि द्रोणादूनम् त्यजेद्भारादधिकम् प्रोक्षयेद्बुधः अनापदि न सर्वत्र क्षालये द्रोणतह परम् कुम्भादूर्ध्वम् द्विजाधान्यम् पक्वम् प्रोक्षणतः शुचि अपक्वम् क्षालनेनैव विशुद्धम् भवति ध्रुवम् भारादूनः परित्याज्यः पक्वधान्यस्य तण्डुलः भारद्वयादधा क्षाल्यस्तदूर्ध्वम् प्रोक्षणाच्छुचिः अन्नम् पक्वम् परित्याज्य मुदक्यान्त्यादि दूषितम् भारषट्कौदनम् क्षाल्यं प्रोक्षणीयं ततः परम् उदक्यान्त्यादिसंस्पृष्टं वस्त्रं प्रक्षालयेत् तथा श्वसूकरखरोष्ट्रादिस्पृष्टं च क्षालयेत् तथा नववस्त्रं च काषायं बहुवस्त्रं तथैव च रक्तवस्त्रं तथा कृष्णम् रक्त प्रोक्षयेत् कम्बलादिगम् तण्डुलेषु तथा धान्ये गुडे गव्येरसात्मके काकादिदूषितांशम् तु त्यक्त्वा सम्प्रोक्षयेद्बुधः द्रवद्रव्यस्य संशुद्धिर्भवेदुत्पवनेन तु दुष्टभाण्डस्थितस्यास्य भवेद्दोषो न चापरः द्रव्याणामग्निपक्वानां धान्यवच्छुद्धिरीरिता अलभ्यलाभे संशुद्धिः प्रोक्षणेनैव केवलम् केशलोमनखस्पृष्टम् कृमिकीटादिदूषितम् अन्नम् तु शुद्धं प्रोक्षणेन घृतेन च क्रीतम् पिष्टमयं सर्वं पुनः पाकेन शुध्यति शूद्रान्त्याशुचिसंस्पृष्टम् त्याज्यमेव न संशयः उच्छिष्टो द्रव्यहस्तस्तु भक्ष्यद्रव्यं तु किञ्चन निधाय शौचं कृत्वाथ प्रोक्षितं ततः अध्विस्तु प्रोक्षणं शौचम् बहूनां धान्यवाससाम् प्रक्षालनेन त्वल्पानाम् शुद्धिर्भेदोदिता परा तैजसानां सुरास्पर्शे स्पर्शे बह्निदाहेन शुद्धता ब्राह्मणस्य विषां क्षालनेन विशुद्धता श्वचाण्डालादिसंस्पर्शे तैजसानाम् तु मार्जनात् प्रोक्षणाच्च विशुद्धि स्यात् तिन्तिण्या ताम्रशोधनम् भस्मनामृज्जलाभ्याम् च मार्जनेन विशुद्धता उदक्या भुक्तकाम्स्यस्य घर्षणेन जलेन च कल्याणे तीर्थयात्रायाम् राष्ट्रक्षोभे च सम्भ्रमे देवोत्सवे च दारिद्र्ये स्पृष्टिदोषो न विद्यते शूद्रानुलोमकाकाद्यैः प्रतिलोमैश्च दूषितम् मृज्जलाभ्याम् विशुध्येत त्वेकविंशतिमार्जनात् अश्मना निर्मितं पात्रम् भस्मनासजलेन तु निर्लेपं शुद्धिमाप्नोति त्वेकविंशतिमार्जनात् अब्जानि शङ्खशुक्त्यादिद्रव्याणि सकलानि तु प्रक्षालनेन शुद्धानि भस्मनामार्जनेन च बहुनात्र किमुक्तेन सर्वं ब्रह्मात्मना बुधाः सर्वदोषनिवृत्त्यर्थम् चिन्तयेत् सुदृढं सदा ब्रह्मरूपेण सङ्ग्राह्यम् सर्वं शुद्धं सदा भवेत् नित्यशुद्धस्य दृष्टिस्तु विशुद्ध्यै भवति ध्रुवम् नित्यशुद्धं हि तद्ब्रह्म सदा सत्यादिलक्षणम् ततस्तद्दृष्टिसंयुक्तम् विशुद्धं सकलं भवेत् अथवा सकलं कार्यं तर्कतश्च प्रमाणतः कारणात्मतया पश्येत् सर्वदोषनिवृत्तये कारणं सर्वकार्याणां परमात्मैव नेतरत् प्रवदन्ति वेदान्ताः स्मृतयश्चादरेण तु अतः समस्तम् परमेश्वरात्मना स्वानुभवेन मानवः विचिन्तनेनैव समस्तमास्तिका विशुद्धतामेति न चात्र संशयः इति श्रेस्कन्दपुराणे सूतसंहितायाम् चतुर्थे यज्ञवैभवखण्डे द्रव्यशुद्धिविचारो नाम चतुश्चत्वारिंशोऽध्यायः